ओं जातवेदसे सुनुवाम सोमराति यतो निदहाति वेदः सनः पर्ष दुर्गान् विश्वानावेव सिन्धुं धृतातिगृहीतामग्निवर्णां तपसा ज्वलं तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वाः पूश्च पृथिवी बहुला न पूर्वी भवातोकाय तनयाय संयोः विश्वानि नो दुर्गः जातवेदसिन्धुर्ननाभागमितातिवर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां प्रतनाजतकं सहमानमुग्रपज्ञगुं भुवेम परमस्तदस्तात् सनः परुषदति दुर्गान् विश्वाक्षामद्देवो अतिदुरितातिग्निः रत्नोषि कमीढ्यो अध्वरेषु सना